कालितराच्छिन्नां भुवनवस्तिं बगलामातङ्गिनी च त्रिपुरां धूम्रां मातङ्गीं कमलदलनयनां सिद्धविद्यां भजामि या साक्षात् कालाग्निरुद्रवपुषः शिवशक्त्यात्मिका प्राचा तासां योगिनस्तु प्रणतिरसिका मे भवन्तु प्रसन्नाः। कृष्णां दंष्ट्राकरालां नरशिरसिरतां मुण्डमालाधरां तां खड्गं चर्म च बिभ्रतीं भुजचतुष्टय संयुक्तलोलां भक्ताभीष्टप्रदात्रीं भुवनभयहरां कालिकां शूलपाणिं ध्याये नित्यं महेशीं हतमहिषुरजः संहितां मोक्षदात्रीं त्रिनेत्रां शुद्धविद्यां नवयौवनरूपिणीं चिन्मयीं सौन्दर्याढ्यां षोडशी पूर्णचन्द्रप्रभवदनचयां राजराजेश्वरी तां चक्रं श्रीपुरमध्यस्थितमथ तनुमध्यां चतुर्भुजां बिभ्रतीं यध्यायत् श्रीविद्यायां ललितामनिशं शक्तितत्त्वात्मिकां त्वाम्। उद्धृताखिलसिन्धुं स्फटिकधवलां शववक्षस्थलस्थां खर्वां दंष्ट्राङ्कुराढ्यां करधुतकरवालां कपालं च खेटकं एकजटां सिताब्जासनरतां तारां भवां भोनिधिं तन्त्राप्तुं शम्भो प्रिया तां नतजनवरदां ध्यायते योगिवृन्दं रक्ताक्षी खड्गमुद्रां त्रिनयनवदनां चण्डिकां भीमनादां दंष्ट्राकरालवक्त्रां भुजगभरणयुतां रौद्रवेषां करालीं सन्ध्यायां रक्तवर्णां शवशिरसि नतां भैरवीं कालरात्रीं ध्यायन्ति योगिनस्तां शमनमहिषिणीं मुक्तिदात्रीं वराङ्गीम्। नग्नां रक्तां त्रिनेत्रां स्वशिरसि करतलधृतखड्गधारिणीतां योनिमुद्रां दधनां रुधिरपानरतां मेखलाचिनधरां भैरव्यासकन्दमातुः कबलितशुचिर्धारां छिन्नमस्तां स्तौमि स्वाहा स्वधाभ्यां ज्वलतनलशिखां मध्यवर्तिं नितान्तां रक्ताङ्गीं रक्तवस्त्रां मणिगणविलच्चारुकुण्डलयुक्तां पद्मासनस्थां चतुर्भुजां शुभकरां पाशाङ्कुशघ्नां तथा पुस्तकं सर्वाभरणोपेतां स्थितमुखीं भुवनानां जननीं त्रैलोक्यरक्षां ध्यायाम्यहं भुवनेशीं सकलजगदुदयस्थितिसंहारहेतुम्। पीतां पीताम्बरां चन्द्रकिरीटां हलमुद्गरां जिह्वास्तम्भयदुष्टानां बगलां भजे सुशोभनां श्यामां मातङ्गकन्यां च मदिरापानतत्परां वीणावादनसंयुक्तां मातङ्गीं श्यामलां भजे धूम्रवर्णां करालां च विधवां रौद्रदंष्ट्रिणीं खरस्थां शवहस्तां धूमावतीं नमाम्यहम्। हंसारूढां पद्महस्तां दिव्याभरणभूषितां कमलाक्षीरसिन्धुस्थां नित्यां सिद्धिं प्रयच्छतीम्। इति स्तोत्रं पठेद्यस्तु दशमहाविद्यासमन्वितं तस्य सिद्ध्यन्ति सकलाः कामनाः कामरूपिणः।